क्वचिदुष्णः क्वचित् शीतः क्वचित् साधारणो मतः। नैकरूपः खलजनः सन्निपात इव ज्वरः। सन्निपातादपि अधिकं विषाणुसंक्रमणरूपं दुष्प्रभावमपि सम्प्रति न्यक्कुर्वत्सु जनसञ्चारसाधनसाधकेषु एकतमोऽहं नारायणदत्तः सनमनं करोमि स्वागतं सकलसंस्कृतानुरागिसज्जनानां संस्कृतार्थम्। सत्यप्रियया च मयापि साभिवादनं संस्तूयते संस्कृतमाने दत्तमानसं सर्वसज्जनसङ्कुलम्। प्रियाः संस्कृतप्रियाः, अनुभवामो वयमपि यत् सज्जनास्तु ते एव ये दुर्दान्तमपि दुर्जनं सायासं सज्जनमिव प्रयतन्ते सज्जीकर्तुं सज्जीकारयितुं वा। अये सत्योद्घाटनशील, तदर्थं तु भवति अपेक्षिता सज्जन समन्विता क्षमाभावान्विता दयाशीलतैव, यथोक्तं महाभारते सुभाषितरूपेणैव। अनुक्रोशो हि साधूनां महद्धर्मस्य लक्षणम्, अनुक्रोशश्च साधूनां सदा प्रीतिं प्रयच्छति। दया ही संतों का सबसे प्रमुख गुण होता है। दया से ही सद्गुणी व्यक्तियों में प्रेम का संचार होता है। Compassion is the characteristic of great religion of saints. It always generates warm affection in the noble-hearted. सुभाषितमिदं महाभारतपरं साम्प्रतमपि अधिभारतम् आहुस्विद् अधिविश्वमेव अनुक्रोशपरा प्रीतिरस्ति आधिक्येन अपेक्षिता इति परिभावयामि। विषाणु संक्रमण काले विना किमपि भेदं रोगिजनान् प्रति इममेव प्रीतिभावं प्रदर्शयन्तः आलक्ष्यन्ते अस्मदीया चिकित्सकाः अपि। सत्यं, कोरोना विषाणु संक्रमण कालिकम् अन्यमपि च घटना प्रवाहं प्रस्तोतुमस्ति जातः कालः अस्मदीय साप्ताहिकीभिः प्रवाहि वार्ताभिः। केन्द्र प्रशासनेन मे मासिकस्य 4 दिनाङ्कतः सप्ताहद्वयं यावत् लॉकडाउन इति आगमनिर्गमरोधावधिः प्रवर्धितः। रक्तनारंग हरित इति वर्गीकृत क्षेत्रीयाभिः नियमावलिभिः सह समग्रमपि राष्ट्रं वर्तते विभक्तम्। साम्प्रतं 30,100 जनपदाः रक्तप्रभागीयाः, 84,102 जनपदाः नारङ्गप्रभागीयाः, 19,103 जनपदाः हरितप्रभागीयाः वर्तन्ते समुद्घुष्टाः। कोरोना महामारी क्रमे जनसञ्चरण संरोधात्मके आगम निर्गम रोधावधौ राज्यान्तरेषु बद्धान् जनान् स्वराज्यं यावत् प्रेषयितुं केन्द्र प्रशासनेन विशिष्ट रेल परिचालनाय अनुमतिः प्रदत्ता। साम्प्रतं श्रमिकाः, तीर्थयात्रिणः, पर्यटकाः, छात्राः, अन्ये चापि जनाः विशिष्ट श्रमिक रेलयान परिचालनेन अनेन स्वस्वराज्यं प्राप्नुयुः। निखिलेपि देशे कोरोना संक्रमणस्य सक्रिय प्रकरणानां संख्या 25,000तोप्यधिका जाता। प्रायः 9,000 संख्याकाः जनाः स्वस्थीभूताः, प्रायशश्च 11,500 संख्याकाः मृताः अपि भूताः। महाराष्ट्र, दिल्ली, राजस्थानादीनि राज्यानि तावत् कोरोना संक्रमणकारणात् अधिकदुष्प्रभाविताः। केन्द्रीय मंत्री प्रकाश जावडेकरः अगादीत् यत् कोविड-19 इत्येतद् विरुद्धं भारते या स्थितिः देशान्तरापेक्षा विद्यते भद्रतरा। भारतेन कोरोना संक्रमण विरुद्धं संघर्षक्रमः सुनियोजितनयेन प्रवर्ध्यते। एतस्माच्चैव जवीयस्य गत्या भारतमस्ति युध्यमानम्। रक्षा प्रमुखेन जनरल बिपिन रावतेन समग्रस्यापि राष्ट्रस्य सैन्यबलसम्बद्धाः कोरोना युद्धे धुरन्धर पदव्यासीनाः ये ते मे मासिके 3 दिनाङ्के विशेष प्रदर्शन पुरस्सरं तत्रापि विशेषतः पुष्पवृष्टिभिः सम्मानयिष्यन्ते। निखिलेपि विश्वे कोरोना विषाणु संक्रमण कारणात् 33 लक्ष संख्यातोप्यधिकाः जनाः संक्रान्ताः सन्ति जाताः। 38,00,000-द्वयादप्यधिकानां जनानां मृत्युसूचनापि सम्पुष्टा। संयुक्त राज्य अमेरिके, इटली, फ्रांस, ब्रिटेन देशाः तावत् सर्वतः सन्ति दुष्प्रभाविताः। कोविड-19 इत्याख्य विश्वापदायाः समाधानाय ब्रिक्स इत्याख्य संघटनस्य विदेशमन्त्रिभिः दृश्यश्रव्यतन्त्रीय समुपवेशनमाध्यमेन यथाशक्यं विमृष्टम्। भारतपक्षतः विदेशमन्त्री एस जयशंकरोऽत्र भागमग्रहीत्। प्रथितोऽभिनेता इरफानः मुम्बईनगरे मृत्युमुपगतः। 53 वर्षदेशीयः अभिनेतायं कर्करोगतः आसीत् प्रपीडितः। तस्य निधनमुपकल्प्य राष्ट्रपतिना, प्रधानमन्त्रिणा, नैकविख्यातजनैश्च शोकः प्रकटितः। राष्ट्रियान्ताराष्ट्रिय पुरस्कारैः सम्मानितः इरफानः चलच्चित्रजगति स्वीया द्वितीययोगार्थं सर्वदैव स्मरिष्यते। दरिया भी मैं, दरख्त भी मैं, झेलम भी मैं, चनार भी मैं,
दैर हूँ, हरम भी हूँ, शिया भी हूँ, सुन्नी भी हूँ। मैं हूँ पंडित। मैं था, मैं हूँ और मैं ही रहूँगा। बॉलीवुड प्रसिद्धाभिनेतुः ऋषि कपूरस्य निधनम् अभवत्। असौ 67-वर्षदेशीयः कर्करोगकारणादेव मृत्युमुपगतः। तदीयं चलच्चित्रजगदभिज्ञानं प्रेमपूर्णचलच्चित्रप्रस्तुतिकारणात् अधिकमेव आसीत्। तथाविध 90तोऽप्यधिकचलच्चित्रेषु अभिनयकारणात् असौ तादृशचलच्चित्रसम्राट् अपि उच्यते स्म। ऋषि कपूर निधनमुद्दिश्य राष्ट्रपति प्रधानमन्त्री गणमान्य जनान्तरैश्च शोकोस्ति अभिव्यक्तः। रोग का नहीं है इलाज दुनिया में और कोई, तो गाओ हो शांति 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 ओम शांति शांति शांति। नवकोरोना विषाणु संक्रमण कारणात् प्रपीडितोऽस्ति सम्प्रति सकलोऽपि संसारः। सर्वत्र एव संसारे कोरोना संक्रमण सरणिं सामाजिकदौर्यं वर्तते परिपाल्यमानम्। एतत् कर्तुं तु लॉकडाउन इति पिधानम् अपि तु भारते जनसञ्चरण संरोधख्यापकम् आगमनिर्गमरोधात्मकमेव तदीयस्वरूपं वर्तते प्रदर्शितमेव प्रशासनेन। आम्, रक्तनारंग हरित प्रभेदैः क्षेत्राणां वर्गीकरणं विधाय किमिव आचर्यते समग्रतः, अपि तु दुर्दान्त विषाणु संक्रमण दुष्प्रभावमेव आकलयितुं जानीमः एतद् विवरणद्वारा। कोरोना विषाणु महामारीग्रस्ते आपत्कालेऽस्मिन् महान् पदक्षेपः पुनरपि विहितः केन्द्रप्रशासनेन। सञ्चरण निरोधनमेतद् अग्रे सारितं सम्प्रति 2 सप्ताहं यावत्। अधुना मे मासस्य 17 दिनाङ्कं यावत् प्रवर्तयिष्यते अयं जनसञ्चरण संरोधः। सममेव देशस्य विविधभागेष्वपि प्रशासनम् अल्पशैथिल्यं प्राददात्। रक्तहरितनारङ्गवर्णानाधृत्य देशोऽस्माकं 3 भागेषु विद्यते विभक्तः। भागत्रये च नियमपुरस्सरं शैथिल्यं प्रददाति केन्द्रप्रशासनम्। पृथक् पृथक् दिङ्निर्देशाः प्रवर्तयिष्यन्ते भागत्रयेभ्योऽमीभ्यः। यथावदेव प्रवर्तितारः प्राक्तनाः सामाजिकदौर्यावधाननियमाः। सम्पूर्णेऽपि देशे रेलसेवाः, विमानसेवाः, मेट्रोसेवाः, अन्ताराज्यभूमार्गपरिवहनं, विद्यालयाः, महाविद्यालयाः, अन्यानि शैक्षणिकसंस्थानानि, भोजनालयाः, चलच्चित्रशालाः, विपणिसङ्कुलानि, क्रीडासङ्कुलानि, धार्मिकक्रियाकलापाः, पूजास्थलानि, सामाजिक-राजनैतिक सांस्कृतिकसमारोहाः, लोकानां गमनागमनम्, अनावश्यकसेवाश्च प्रतिबन्धिताः अवधौ अस्मिन् सायं 7 वादनारभ्य प्रातः 7 वादनं यावत्। स्वास्थ्यकारणानि अतिरिच्य 65+ वृद्धाः जनाः, गर्भवत्यो महिलाः, बालाश्च गृह एव भवितारः। हरितवर्णचिह्नित भागेषु प्रतिबन्धित व्यवहारान् विहाय सर्वेभ्योऽपि आर्थिक औद्योगिक क्रियाकलापेभ्यः, विपणिभ्यः, उह्यमानाल्पजनबसयानेभ्यः, उह्यमानवस्तुपरिवहनेभ्यश्च विशिष्ट शैथिल्यं प्रदीयते। रक्तवर्णचिह्नित क्षेत्रेषु सर्वविध व्यापारिक परिवहनेभ्यः, प्रसाधनागारेभ्यश्च शैथिल्यं नैव प्रदास्यते। रक्तक्षेत्रेषु अमीषु नगरक्षेत्रेषु केभ्यश्चित् आर्थिक निर्माण कार्येभ्यः, विशिष्टार्थिक क्षेत्रेभ्यः, खाद्य प्रसंस्करणेभ्यः, पशुपालनाय, आयुषादि समेताभ्यः सर्वविध स्वास्थ्य सेवाभ्यः, अनुमत नैज कार्यालयेषु प्रतिशतं 33 कार्मिकेभ्यः तत्परिवहनेभ्यश्च विशिष्टानुमतिः प्रदीयते। चतुश्चक्रिकायां चालकमतिरिच्य अनुमतजनद्वयाय, द्विचक्रिकावाहने केवलं जनाय एकस्मै एव विशिष्ट शैथिल्यमिदं प्रदीयते। नारङ्गचिह्नित क्षेत्रेषु रक्तक्षेत्रेभ्यः प्रदीयमान शैथिल्यानि समेत्य सर्वसंस्थानेभ्यः, चालकेन समं जनद्वयान्वित कैब सेवाभ्यः, अनुमत क्रियाकलापेभ्यः, लोकानां परिवहनानां च अन्तर्जनपदगमनागमनार्थं विशिष्ट शैथिल्यम् उपपाद्यते। समुत्थापित पदक्षेपेभ्यः अमीभ्यः प्रशासनं कोरोना महारोगं यथाशीघ्रं नियन्त्रयिता। वार्तावलिवृत्तं DD न्यूज़।
आगम निर्गम रोधात्मके जनसञ्चरण संरोधात्मके वास्मिन् काले समेऽपि सामाजिक दौर्यं सन्ति परिपालयन्तः। आम्, एतस्मादेव चिन्तयामि अहं यत् अस्मत् त्रिज्याप्रभागान्तर्वर्ति संवादक्रमः कथं प्रपूर्येत इति। सामयिकी चिन्ता इयं, परं सामाजिकान्तर्जाल सौविध्यसहकृतास्तु स्मः एव ननु वयम्। भवतु, तं क्रमम् अग्रे यथाशक्यं योजयिष्यामः वयम्। अधुना किमपि अन्यमुपायं पुरस्करोतु। तदा तु पूर्वप्रसारितेषु एव वार्तावलीयसंवादक्रमेषु एलेक्स् हेङ्की इत्यनेन योगभौतिकविज्ञानविशारदेन सह साधितं संवादमेव पुनः प्रस्तुमो वयम्। योगायुर्वेद पद्धति पुराचीन रुजामुपचार द्वारा भारतं सकल विश्वस्य राजधानीत्वेन प्रख्यापयितुम् अर्हतः इति सबलं प्रतिपादयति संस्कृतानुरागी प्रोफेसर एलेक्स् हेङ्की। वेदांत योगायुर्वेदेषु गहन रुचिमान् प्रोफेसर एलेक्स् वर्यः 30 वर्षाणि यावत् देश विदेशेषु महर्षि महेश योगिनः भावातीत ध्यानं वैदिक विज्ञानं च अध्यापयन् व्यतीयापितवान्। Professor Alex, you have studied theoretical physics from Cambridge and MIT. How did you turn to Vedas and yoga? After I finished my Cambridge degree, I had great confidence in my ability. I took my first 2 years of graduate school at Massachusetts Institute of Technology. I took my first 2 years at MIT in 1 year. But it caused me considerable anxiety. So before the graduate exam for the first 2 years came up, I started to get sleepless nights and mild panic attacks. I didn't want this to continue, and a couple of months later I heard about transcendental meditation as taught by His Holiness Maharishi Mahesh Yogi. I learnt in Cambridge, Massachusetts, and I have never regretted it. I absolutely loved it from the first time I started. Professor, it is widely believed that Vedas and Upanishads are mere philosophy with little connection with science. What is your take? When you look deeply into the Vedas and the various Vedic sciences, they contain very important information about the structure of many things. And if you use these ideas, particularly in Ayurveda, to try and understand more deeply how the world works, in the case of Ayurveda, in biology, you find that if you use Ayurveda, you can greatly expand our understanding of biology and medicine. Because without the workings and the inputs from Ayurveda, you find you get an idea of biology which simply will not work in practice. It also is so far removed from reality that you cannot actually give the right kinds of medicine to patients in need. And the result is that you have a disease crisis of chronic disease which threatens the whole world in many, many different ways. Professor Heङ्ky, according to you, what is the science behind yoga? Yoga was taken initially, and you see it described in the Upanishads with the descriptions of the children like the young Svetaketu or the young Maharshi Bhrigu. You find that these children were given special training and that training is what we now call yoga. And the idea from the ancient rishis is that yoga, and particularly the last 3 limbs of yoga, the system of meditation, yoga meditation, can expand the mental potential of the individual. And you can actually help a person become all that they are meant to be in this lifetime. And without yoga, the potential of the person is stunted. With yoga, with meditation, with transcending, going to the depth of consciousness, finding the infinite potential of the mind in the depth of consciousness, which is very easy to do when it's rightly taught. This turns the individual into everything that he is meant to be. This is what we really want today in education. It's extremely relevant today. We are doing our best in India through the university where I work,
Swami Vivekananda Yoga Anusandhan Sanstana, SVYASA for short. We are doing our utmost to help bring yoga to health, to business, but particularly to education, because in order for India to become all she should be, all her citizens should become all that they should be. Professor, you at SVYASA University are deeply involved in researching the effects of yoga on human mind and body. Any interesting insight that you can share with us? One of my students was made valedictorian the year before last for the following result he obtained. He investigated a shloka from the Hatha Yoga Pradipika, which says that the asana which most effectively enhances the pranic energy in the body and therefore improves health the most is Padmasana. So he compared two groups who could sit in Padmasana for up to half an hour, and the same person came 6 times. They sat for 10 minutes in a chair and 10 minutes in Padmasana, lotus posture. They sat for 20 minutes in a chair and then 20 minutes in lotus posture. Then they sat for 30 minutes in a chair and 30 minutes in lotus posture. Now the interesting thing, Sunil, is this. When they sat in a chair, their energies began to go down between before and after. But when they sat in lotus posture, the energy didn't change for the first 10 minutes. Then after 20 minutes it went up slightly, and after 30 minutes it had gone up a very great deal. So this tells you a very precise, we measured this, I may say, with a special acupuncture meridian energy measuring machine, which measures the energy of the pranic energy in what we would say are the nadis in the yoga system. Now here you have a direct verification of a prediction of yoga from the ancient texts on the body. Now let me tell you something about health. When we give yoga of almost the same kind whether people have low blood pressure or high blood pressure. Now if people have low blood pressure and do yoga, the blood pressure is restored to normal. If you have high blood pressure and you do yoga, the blood pressure reduces. It comes back to normal. Now when you give a drug, you either give a drug of one kind which increases the blood pressure if you have hypotension and decreases the blood pressure if you have hypertension. Now, if you give the wrong drug, you meet with complete disaster. You can threaten the person's life. But with yoga, you give almost the same yoga program and the whole distribution narrows. You start with, if you are doing a study of 100 patients on blood pressure, and some are hypotensive and some are hypertensive, then you can, with the same yoga program, bring both sides back to normal. You narrow what is called the standard deviation. You decrease the standard deviation. This is a much more powerful system than anything in Western medicine. And when you look at this, you get astonishingly powerful results. Thank you very much, Professor Alex. Thank you for sharing with us your deep insights into the science of yoga. Our viewers are lucky to have heard your views. Thank you very much. Namaskar. Namaskar. योगं भौतिकं विज्ञानं च परस्परं योगं तदीय प्रभावमपि सर्वथा परिशील्य च भवितुं शक्नुमो वयम् उन्नतोन्नताः सर्वस्मिन्नपि काले इति निःसंशयम्। उचितमेव इदं परम् अस्मिन् हि काले तु सर्वे गृहान्तरवर्तिनो भवितुं वर्तन्ते विवशायिताः। ज्ञानार्जनकालः भवेदयं मनोरञ्जनकालोऽपि तदर्थमेव वयमपि समुपस्थिताः इह। दर्शकाः जानन्ति भवन्तः यत् संस्कृतशब्दज्ञानपूर्वकं मनोरञ्जनं विधातुमेव प्रस्तूयते अस्माभिः पाक्षिकी गीतानुवादस्पर्धा। सम्यक् स्मृतवती भवति। दर्शकाः अपि स्मृतवन्तो भवेयुः एतत् पाक्षिकं स्पर्धागीतम्। अपने लिए
जिए तो क्या जिए अपने लिए, जिए तो क्या जिए तू जिए दिल जमाने के लिए, अपने लिए जिए तो क्या जिए अपने लिए, जिए तो क्या जिए तू जिए दिल जमाने के लिए, अपने लिए जिए तो क्या जिए। प्रिय दर्शकाः, यथाशक्यं संशुद्धम् अनूद्य गीतमिदम् अस्य मासस्य 4 दिनाङ्कं यावत् भवद्भिः प्रेषणीयम्। तदनु तत्सप्ताहान्ते एव अर्थात् मे मासिके 9 दिनाङ्के गीतानुवादस्पर्धायाः विजेतॄणां निर्णयपुरस्सरम् उद्घोषयिष्यते। सत्यप्रिये, अवशिष्यते वा साम्प्रतिके संक्रमणकाले कश्चन अग्रिमोऽपि क्रमः? क्रमस्तु वर्तते कार्यक्रमान्तस्य, परं विषमेपि परिस्थितिशेषे संस्कृता एव गीतसङ्गीत शृङ्खला सर्वत्र श्रुतिपथे समागच्छेद् इति ध्यात्वा सुप्रसिद्धं भजनगीतमेकं संस्कृतीकृत्य कार्यक्रमान्ते प्रस्तूयते अस्माभिः। पायोजी मैंने इत्यारम्भकगीतस्य संस्कृतानुवादकोऽस्ति वाराणसेयः प्रत्युत्पन्नमतिः आलोककुमारः। स्वीयगभीरस्वरेण समलङ्कृत्य संस्कृतगायकपदवीं भजते असमराज्यीयः रञ्जनबेजबरुवा वर्यः। तर्हि प्रियदर्शकाः, गीतश्रवणपुरस्सरं विषाणुसङ्क्रमणसरणिं विच्छेदयितुं पृथक् कृत्वा समस्यां च सर्वथा अपास्तुं परास्तुं च विपरीतकालं ससुखं समासतः एकान्ते समासनीयम् इति शुभम् आकाङ्क्ष्य पुनराविष्कुर्मः नमोञ्जलिमस्माकम्। प्राप्तं हि मया प्राप्तं हि मया रामरतन धनमाप्तं, प्राप्तं हि मया रामरतन धनमाप्तं, वस्तु अमूल्यं सद्गुरुणा मे, वस्तु अमूल्यं सद्गुरुणा मे, कृपया हि प्रदत्तं रे। प्राप्तं हि मया रामरतन धनमाप्तं, प्राप्तं हि मया रामरतन धनमाप्तं। जन्म जन्मानां वित्तमाप्तं, जन्म जन्मानां वित्तमाप्तं, अन्यधनं हि अनित्यं। प्राप्तं हि मया रामरतन धनमाप्तं, प्राप्तं हि मया रामरतन